ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे आदौ तावत् अस्माभिः पाघ्राद्माधेर्त्रिशः इत्यस्य सूत्रस्य तत्र अन्यानि उदाहरणानि अपि दृष्टानि। विगतपाठे अत्र पिबतीति पिबः इति उदाहरणम् अस्माभिः दृष्टं। गतपाठे तु तत्र जिघ्रतीति जिघ्रः, धमतीति धमः, धयतीति धयः, धया कन्या इति स्त्रीलिङ्गे तत्र विशिष्य विचारः कृतः। तत्र धेटष्टित्वात् स्तनन्धयी इति खशीव ङी प्राप्तः, परन्तु सः ङीप् अत्र न भवति। अत्र खशः अन्यत्र नेष्यते इति हरदत्तेन उच्यते। नाम खशः अन्यत्र तत्र ङीप् न भवति इत्युक्तम्। अतः तत्र धया कन्या इत्येव स्त्रीलिङ्गे भवति इति तत्र विचारः पठितः। हरदत्तमतः अयुक्तः इति व्याख्यायाम् अपि अस्माभिः पठितम्। हरदत्तं मतम् अयुक्तं। ततः तत्र पश्यतीति पश्यः इति साधितं। वार्तिकं पठितं घ्रस्संज्ञायान् न इति। तत्र व्याघ्रादिभिः इति निषेधात् किन्न जिघ्रेति आदेशः न इति बहवः। कुतः उपमिदं व्याघ्रादिभिः इत्यत्र व्याघ्र इति प्रयोगः दृश्यते इति कारणात् इति तत्र पठितं। तदनन्तरम् अनुपसर्गाल्लिम्पविन्दधारिपारिवेद्युदेजि चेति साहिभ्यश्च इति सूत्रम् अस्माभिः पठितं। तत्र सोपसर्गाः यदा एते धातवः न भवन्ति, सूत्रपठिताः धातवः, तदा शप्रत्ययः भवति एभ्यः कर्तृर्थे इति पठितं। तत्र विन्दः, लिम्पः, विन्दः, धारयः, पारयः, वेदयः, उदेजयः, चेतयः, अपि च सातयः, सातिः सुखार्थः, सौत्रः हेतुमण्यन्तः धातुः अत्र गृहीतः इति एतानि रूपाणि पठितानि। ततः वासरूपन्यायेन क्विपि सात् इति रूपमपि सिद्ध्यति। सात् परमात्मा णेर्लोपः भवति, नाम सात् इति णन्तात् धातुः। सात्वन्तो भक्ताः इति उदाहरणान्तरं दृष्टं। शहमर्षणे चुरादिः धातुः स्वीकृतः। हेतुमण्यन्तो वा साहयः नाम सूत्रे अन्तिमः यः धातुः तद्विषये उक्तम्। प्रत्युदाहरणं तु प्रलिपः इति दृष्टं। तत्र उपसर्गस्य प्रयोगः, उपसर्गः उपपदभूतः अस्ति, अतः शप्रत्ययः न भवति, अजेव भवति इति। वार्तिकं तत्र पठितं नौ लिम्पेर्वाच्यः इति। नु इति उपसर्गभूते उपपदे परतः लिम्पधातोः शप्रत्ययः वक्तव्यः। लिम्पादेवाः इति पठितम्। अनन्तरं वार्तिकान्तरमपि अत्र पठितं गवादिषु विन्देः संज्ञायाम् इति। तत्र गवादिषु उपपदेषु विन्दधातोः संज्ञायां गम्यमानायां शप्रत्ययः भवति इति वार्तिकस्य अर्थः दृष्टः। गोविन्दः, अरविन्दम् इति रूपद्वयं साधितम्।
ततः ददाति दधात्योर्विभाषा इति सूत्रं पठितं। नाम डुदायधारणपोषणयोः डुदायदाने अपि च डुदायधारणपोषणयोः इति तत्र द्वयोः धात्वोः कर्तृर्थे शप्रत्ययः भवति विकल्पेन। अतः तत्र ददः दधः इति उदाहरणं भवति। पक्षे तु वक्ष्यमाणः णप्रत्ययः भवति इति उक्तमेव। अनुपसर्गादित्येव नाम णप्रत्यये पक्षे अग्रे दायः धायः इत्यादीनि रूपाणि प्रायः वक्ष्यन्ते। आम्, अनुपसर्गादित्येव। उपसर्गः यदि भवति तदा तु एषा व्यवस्था नास्ति। तदा तु प्रदः प्रधः इति एतद्रूपद्वयमेव भवति अजन्तम्। ततः ज्वलितिकसन्तेभ्यो णः इति अग्रे सूत्रम् अस्माभिः पठितम्। तत्र ज्वलादयः कसन्ताः ये धातवः तेभ्यः णप्रत्ययः भवति इत्युच्यते। इति शब्दः आद्यर्थः ज्वलादिभ्यः कसन्तेभ्यः वाणः स्यात् पक्षे अच्। ततः ज्वालः ज्वलः चालः चलः अनुपसर्गादित्येव उज्ज्वलः। उपसर्गः यदि अस्ति तदा तु णप्रत्ययः न। ततः तनोतेरुपसङ्ख्यानम् इति अग्रे वार्तिकं पठितं। तत्र उक्तम् इह अनुपसर्गादिति विभाषा इति च न सम्बध्यते। अवतनोतीति अवतानः इति रूपं साधितं। तदनन्तरं स्याद्विधासृसंस्रवतीर्णवसावहरि लिहश्लिषश्वसश्च इति सूत्रं पठितं। शेङ् प्रवृत्तिभ्यः नित्यं नः स्यात् इति सूत्रस्य अर्थः दृष्टः। तत्र उक्तं शेङः अवस्यतेश्च आदन्तत्वात् सिद्धे पृथग्ग्रहणम् उपसर्गे कं बाधितुं। कप् प्रत्ययस्य बाधनाय अनयोः ग्रहणं वर्तते। अवश्यायः प्रतिश्यायः इति उदाहरणं प्रदत्तम्। आदन्तात् तु दायः धायः सत्यं पूर्वं पक्षेण न वक्ष्यते इत्युक्तं खलु। ददाति दधात्योर्विभाषा इत्यत्र तत्र णप्रत्यये सति दायः धायः इति एतद्रूपद्वयमपि अस्माभिः साधितं। ततः तत्र व्याधः व्याध इत्यस्य व्याधः सुरुगतौ आङ्पूर्वः सम्पूर्वश्च अतः आस्रावः संस्रावः अत्यायः अवसायः अवहारः लेहः श्लेषः श्वासः इत्यादयः प्रयोगाः अथवा इत्यादीनि उदाहरणानि अस्माभिः अत्र साधितानि इति इदम् अन्तिमं सूत्रं गतपाठे पठितं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अवश्यायः प्रतिश्याय इति शेङः आत्वे कृते आतो युक् आदिति आदन्तस्य उदाहरणसूचनम् इदं सूचनं। दायः धाय इति णे आतो युक् व्याध इति व्यधेरणे उपधा वृद्धिः आस्रावः संस्राव इति णे अचौण्यणिति वृद्धिः आवादेशः अत्याय इति अतिपूर्वादिर्णधातोर्णे वृद्ध्यायादेशौ अवसाय इति अवपूर्वात् शोन्तकर्मणि इत्यस्मादणे आत्वे आतो युक् लेहः श्लेष इति णे लघुपदगुणः श्वास इति णे उपधा वृद्धिः इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयं चतुर्थः पाठः अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः आरब्धः भवति। पञ्चमेऽस्मिन् पाठे अस्माभिः अग्रिमं सूत्रं
पठ्यते। तत्र अग्रिमं सूत्रम् अधुना भवति मूले व्याख्यायाञ्च दुन्योरनुपसर्गे इति। सूत्रे तत्र दुन्योः इति पञ्चमी विभक्तेः नैव षष्ठी विभक्तेः द्विवचनान्तम् इदं भवति। अनुपसर्गे इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र पदद्वये अपि समासः वर्तते, विग्रहः कर्तव्यः। विस्तरेण अर्थज्ञानाय विग्रहः आवश्यकः। दुश्च निश्च दुनी, दुश्च नीच, दुश्च नीश्च दुनी, तयोः दुन्योः इतरेतरयोगद्वन्द्वः भवति। न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे सप्तम्यन्तं भवति, नै तत्पुरुषसमासः च अत्र भवति। व्याख्याता कथयति दुनोतेः नयतेश्च इत्यर्थः। नाम दु धातुः तुदु उपतापे इति पठितः खलु, अपि च णीयप्रापणे इत्यनयोः धात्वोः ग्रहणमत्र सूत्रे प्रथमपदे कृतं वर्तते। एवं खलु। अनुपसर्गे इति तु अस्य तु विग्रहः ज्ञातः एव। व्याख्याता कथयति दवशब्दं साधयितुमाह। प्रकृते किम् अनुवर्तते आदौ एतदपि पश्यामः। तत्र ज्वलितिकसन्तेभ्यो णः इत्यतः णः इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। तत्र व्याख्यात्रा उच्यते दवशब्दं साधयितुमाह नीसाहचर्यादिति मूले पश्यामः। नीसाहचर्यात् सानुबन्धकात् दुनोतेः एव णः। नाम नी इति धातुः यः वर्तते णीयप्रापणे सः सानुबन्धः खलु। अतः प्रकृते सानुबन्धकस्य नीयधातोः साहचर्यकारणात् दु धातुः अपि सानुबन्धकः एव अत्र गृहीष्यते खलु। तत्र अखिले गणपाठे यदि वयं दु धातुं पश्यामः तर्हि तत्र भुवादिगणे अपि दु इति धातुः वर्तते, स्वादिगणे अपि दु इति धातुः वर्तते। भेदः एषः, भुवादिगणे तु दु धातुः निरनुबन्धकः नाम केवलः दु इति रूपेण पठितः। स्वादिगणे तु टुदु उपतापे एवं रीत्या टु इति सानुबन्धकः नाम टु इति अनुबन्धसहितः वर्तते धातुः। व्याख्याता कथयति, अपि च मूले अपि उच्यते, नाम मूलस्य व्याख्यां कुर्वन् व्याख्याता कथयति नीयधातुः सानुबन्धकः तत्साहचर्यात् टुदु उपतापेति स्वादिगणस्थादेव णप्रत्ययः भवति इति भावः इत्युच्यते। एवं खलु। तदेव दुनोतेरेव ग्रहणं नाम स्वादिप्रकरणस्य एव ग्रहणं भवति इति भावः। अग्रे कथयति दवतेस्तु पचाद्यच दवः इति। ततः पूर्वं व्याख्यात्रा किमुक्तं, दवशब्दं साधयितुम्। अस्तु दवतेस्त्विति, परन्तु ततः पूर्वं प्रयोगं पठामः।
दुनोतीति दावः इत्युक्तं खलु। तत्र दु धातोः णप्रत्ययः भवति, वृद्धिः जायते। धातोः दौ अ तदनन्तरम् आवादेशः भवति। दाव अ दाव विभक्ति कार्ये कृते सति दावः दावौ दावाः इत्यादीनि रूपाणि भवन्ति। नाम उपतापं करोति यः सः दावः इत्युच्यते। दवते स्त्विति नाम दुगतौ इति धातुः किं कथ्यते अग्रे दुद्रुगतौ। द्रु इति न वक्तव्यं, दु इत्येव वक्तव्यम्। अतः व्याख्यायां द्रु इति यद् मध्ये दृश्यमानं वर्तते तद् अपाकर्तुं शक्यते। दोषवशात् सः पाठः जातः इति मया अनुभूयमानम् अस्ति। दुगतौ इति भौवादिकस्य निरनुबन्धकात् पचाद्यचित्यर्थः। तत्र तु अजेव भवति। अतः दवति इति दावः नाम गमनं करोति, गच्छति इति। क्षन्तव्यं, दवति इति दवः इति रूपं तत्र। दुन्योरनुपसर्गे इत्यत्र तु सानुबन्धकस्य एव ग्रहणे सति तत्रापि नीय इति निरनुबन्धकः नास्ति धातुपाठे, सानुबन्धकः एव अस्ति। अतः सानुबन्धकस्य साहचर्यकारणात् प्रकृते दु धातोः अपि सानुबन्धकस्य एव ग्रहणं भविष्यति। अतः स्वादिगणे विद्यमानादेव उपतापार्थकादेव णप्रत्ययः, तेन दावः उपतापं करोति इत्येतस्मिन् अर्थे दाव इत्येव प्रयोगः। दुगतौ इति तु यः भौवादिकः तस्मात् तु अच् प्रत्ययः एव इति सिद्धान्तः अत्र विशिष्टः पठितः वर्तते। तदेव मूले उक्तमेव दवतेस्तु पचाद्य च दवः। णी धातोः उदाहरणमुच्यते नयतीति नायः। णप्रत्यये सति तर्हि यः नयति सः नायः भवति। उपसर्गे तु प्रदवः प्रणयः नाम उपसर्गे तु उभयत्रापि तत्र अच् प्रत्ययः एव भवति। यतः सूत्रे णप्रत्ययस्य कृते निषेधः उक्तः वर्तते, अनुपसर्गे इत्युक्त्वा इति भावः। समीचीनम्। अतः अत्र एतत् सूत्रगताः एते विशेषाः भवन्ति, ये अस्माभिः भवन्ति ज्ञातव्याः। अस्तु, इदानीं वयम् अग्रिमं सूत्रं प्रविशामः, पश्यामः किम् अस्ति अग्रिमं सूत्रम्। अग्रे सूत्रं भवति विभाषाग्रहः इति। तत्र सूत्रे विभाषा इति प्रथमं पदं भवति। प्रथमान्तं, प्रथमाविभक्त्यन्तं। ग्रहः इति षष्ठी नैव पञ्चमी विभक्तेः एकवचनान्तं भवति। गतसूत्रे तु दुन्योः इति षष्ठ्यन्तमासीत्, परन्तु सा षष्ठी पञ्चम्यर्था आसीत्, नाम पञ्चम्यर्थे षष्ठी आसीत् व्यत्ययद्वारा। एवं खलु? आम्। प्रकृते ज्वलितिकसन्तेभ्यो णः इत्यतः णः इत्यनुवर्तते। धातोः प्रत्ययः परश्च, एते च अधिकाराः अत्र सम्बध्यन्ते। तत्र व्याख्याता कथयति णो वा ग्रहधातुः उपादानार्थकः अस्माभिः सुपठितः पूर्वम्। अतः तस्मात् कर्तृर्थे विकल्पेन णप्रत्ययः भवति इति सूत्रस्य अर्थः। अतः मूले उक्तमेव साक्षात् णो वा नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। पक्षे अच् नाम णप्रत्ययः यस्मिन् पक्षे न भवति तस्मिन् पक्षे अच् प्रत्ययः भवति इति उच्यते। समीचीनम्। अग्रे उक्तं व्यवस्थितविभाषेयं नाम एषा
व्यवस्थितविभाषा भवति। कुतः? तत्र उक्तं खलु व्याख्यातः इदं शाच्छोः इति सूत्रे भाष्ये स्पष्टं। नाम एषा विभाषा व्यवस्थितविभाषा अस्ति इति शाच्छोरन्यतरस्याम् इति सूत्रे भाष्ये उक्तं वर्तते। यद्यपि एषः विषयस्तु स्पष्टः अस्ति एव। ग्रहधातोः कर्तृर्थे अणप्रत्ययपक्षे उपधः वृद्धौ च ग्राहः इति प्रयोगः भवति। यस्मिन् पक्षे अणप्रत्ययः न भवति तस्मिन् पक्षे निमित्ताभावात् उपधावृद्ध्यभावे अच् प्रत्यये सति ग्रहः इति प्रयोगः च भवति। परन्तु व्यवस्थितविभाषा अस्ति एषा इति कथनेन कश्चन विशेषः उच्यमानः वर्तते। किं तेन जलचरे ग्राहः ज्योतिषी ग्रहः कः अभिप्रायः इति चेत् मूले व्याख्यातारं पश्यामः। जलचरे मत्स्यादौ वाच्ये णप्रत्यये उपधः वृद्धौ ग्राहः इत्येव भवति। एवं खलु? तस्य कृते वयं ग्रहः इति वक्तुं न शक्नुमः। अर्थविशेषे व्यवस्था क्रियते अनया विभाषया। अर्थविशेषे अपि व्यवस्था क्रियते अनया विभाषया इति कृत्वा एषा व्यवस्थितविभाषा वर्तते। ज्योतिषी ग्रहः व्याख्याता कथयति ज्योतिषी सूर्यचन्द्रादौ वाच्ये अच् प्रत्यये ग्रहः इत्येव भवति इत्यर्थः। वयं जलचरस्य कृते ग्रहः अथवा तत्र सूर्यचन्द्रादीनां कृते ग्राहः इति वक्तुं न शक्नुमः। जलचरश्चेत् कश्चन तर्हि ग्राहः इत्येव। सूर्यादिः कश्चन यदि वर्तते सः ग्रहः इत्येव इति अत्रत्यः कश्चन विशेषः भवति। समीचीनम्। अग्रे उच्यते भवतेश्च व्याख्यातः भवतेश्चेति णो वेति वा णो वा इति शेषः पक्षे अच् इति काशिका व्याख्यातः काशिकेति नाम भाष्ये तु न दृश्यते इति भावः। भाष्ये तु न दृश्यते। तत्र उच्यते भवो देवः संसारश्च भावाः पदार्थाः। तत्र व्याख्याता कथयति इयमपि व्यवस्थितविभाषैव नाम काशिकायां या उच्यमाना वर्तते। तदाह भवो देवः तत्र व्याख्यायां भावो देवः इत्येव जातमस्ति तत् सम्यक् कुर्वन्तु। भवः देवः इति तत्र कर्तव्यं सम्यक्। व्याख्याता कथयति महादेवः इत्यर्थः। महाश्चासौ देवः नाम ईश्वरः तस्यापि नामान्तरम् इदं भवति भवः इति सम्यक्। ततः आम् णो वेति शेषः महादेव इति अग्रे कथयति अत्र अजेवेति भावः नाम भवः इत्यत्र अजेव भवति इति। भावाः पदार्थाः अत्र ण एव इति भावः अत्र णप्रत्ययः एव भवति इत्युच्यते। अग्रे कथयति ननु भवतेश्च इति व्याख्याता कथयति ननु भवतेश्च इति णविकल्पस्य भाष्ये अदर्शनात् कथं भाष्यमते भावशब्दः इत्यतः आह भाष्यमते त्विति मूले पठनीयं। भाष्यमते तु प्राप्त्यर्थात् चुरादिण्यन्तात् अच् एवं खलु नाम प्राप्त्यर्थकः चुरादिः यः भूधातुः ण्यन्तः तस्मात् अचि सति भाव इति शब्दः सिद्धः भवति। कथयति भावयति प्रापयति स्वकार्यम् इत्यर्थे भूप्राप्तौ इति चुरादिण्यन्तात् भावि इत्यस्मात् अच् प्रत्यये णिलोपे भावशब्दः इत्यर्थः।
भाष्ये एतत् सूत्रे एव इदम् उक्तम् अस्ति अथवा स्थलान्तरे उक्तम् अस्ति इत्येतदर्थं तु अस्माभिः स्वाध्यायशीलैः भाष्यमेव एकवारं द्रष्टव्यं भवेत् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अत्र अग्रिमं सूत्रं पश्यामः, पठामः। अग्रे सूत्रं वर्तते गेहे कः इति। गेहे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। गेह इति शब्दस्य कः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। प्रकृते विभाषा ग्रहः इत्येतस्मात् ग्रहः इत्यनुवर्तते। धातोः प्रत्ययः परश्च एतेषां च अनुवर्तनम् अत्र भवति। व्याख्याता कथयति विभाषाग्रहः इत्यस्य अपवादः। एवं खलु, येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः। तत्र मूले सूत्रार्थोऽपि उक्तः वर्तते। गेहे कर्तरि ग्रहेः कः स्यात्, नाम क इति प्रत्ययो भवति। व्याख्याता कथयति गृहमिति मूले पश्यामश्चेत् गृह्णाति धान्यादिकम् इति गृहम्। एवं खलु, धान्यादीनां ग्रहणं करोति यत् तत् गृहम् इत्युच्यते। व्याख्याता कथयति ग्रहीज्या इति सम्प्रसारणं पूर्वरूपं च। ग्रहीज्या वैव्यधिवष्टि विचति वृश्चति वृच्छति भृज्यतीनाम् इति च। अस्मिन् सम्प्रसारणविधायके सूत्रे प्रथमः एव धातुः ग्रह इति अस्ति। अतः सम्प्रसारणं भवति, रेफस्य स्थाने ऋ वर्णः सम्प्रसारणभूतः आयाति। ततः अयं प्रयोगः सिद्धः भवति। गृह इति विभक्तिकार्ये कृते सति गृहम् इति सिद्ध्यति नपुंसकलिङ्गे। अग्रे व्याख्याता कथयति ननु गृहादाराः इति कथम्। एवं खलु, गृहादाराः कथयति गेहे कर्तरि एव वाच्ये कप्रत्ययविधानात्। एवं खलु, कर्तृर्थे एव वाच्ये कप्रत्ययः भवति इति। इत्यत आह तात् स्यात् इति। मूले उक्तं खलु तात् स्यात् गृहादाराः, गृहाः दाराः। व्याख्याता कथयति दारेष्वपि गृहाः इत्यमरः इति। नाम तात्स्थ्यं नाम गृहे एव तिष्ठन्ति ये ते दाराः, अतः कृत्वा ते दाराः अपि गृहाः इत्युच्यन्ते। दारशब्दः पत्न्यर्थकः नित्यबहुवचनान्तः पुल्लिङ्गे भवति। सम्यक्। अतः तत्र अयं प्रयोगः अस्मिन् अर्थे अपि प्रयुज्यते इति। दारशब्दार्थे अपि प्रयुज्यते। तत्र अमरकोशस्य अपि उदाहरणं दत्तमेव इति अत्रत्यः कश्चन विशेषः। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति शिल्पिनी षुन् इति। तत्र शिल्पिनी इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। शिल्पिन् इति एतस्य शब्दस्य। षुन् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। धातोः प्रत्ययः परश्च एते अधिकाराः अत्र लभ्यन्ते।
तत्र सूत्रार्थः उच्यते मूले। क्रियाकौशलं शिल्पं तद्वत् कर्तरि ष्वन् स्यात्। एवं खलु। नाम क्रियायां कुशलतारूपं शिल्पं यस्य कर्तुः भवति तादृशकर्तृर्थे वाच्ये धातोः ष्वन् प्रत्ययः भवति इति सूत्रस्य अर्थः अत्र ज्ञातव्यः। तद्वत् कर्तरि अर्थात् तादृशशिल्पवान् कर्ता यः भवति तादृशकर्तृर्थे, नाम सामान्यः कर्तात्तर्म, सः कर्ता शिल्पी स्यात्। तदा तत्र धातोः अयं ष्वन् प्रत्ययः भवति। व्याख्याता कथयति नृतिखनिरञ्जिभ्य एव इति वार्तिकमिदं। तत्र मूले दृश्यते खलु वार्तिकं। नृतिखनिरञ्जिभ्य एव, तत्र नृतिगात्रविक्षेपे खनु अवधारणे रञ्ज इति रागे धातुः भवति। एते ये धातवः सन्ति एतेभ्य एव, अन्यथा एतद्वार्तिकाभावे सर्वस्मादपि धातोः तत्र शिल्पिकर्तरिवाच्ये अयं ष्वन् प्रत्ययः प्राप्तः भवति। एवं खलु। तत्र नृति गात्रविक्षेपे धातोः साध्यते। नर्तकः शुनः उ अवशिष्यते। युवोर्णाको इत्यनेन तस्य स्थाने अकादेशः भवति। अतः नर्त अक ईदित अयं धातोः गुणः भवति, लघुपदगुणः भवति नर्त अक। नर्तक विभक्तिकार्ये कृते नर्तकः इति रूपं तत्र सिद्धं भवति। ततः स्त्रियाम् उदाहरति। नर्तकी व्याख्याता कथयति षित्वात् ङीषिति भावः केन? षिद्गौरादिभ्यश्च स्त्रियां ङीषः प्रवृत्तिः भवतु इत्येतदर्थमेव श्वुनः षित्वं विहितं सूत्रकारेण। खनु अवधारणे इत्यस्मात् खनकः स्त्रियां खनकी। व्याख्याता कथयति दंशसंज्ञसंज्ञांशमिति सूत्रे रजक रजन रजस्सूपसङ्ख्यानम् इति वार्तिकं। तद् अर्थतः सङ्गृह्णाति असि अके अने चेति। आदौ तु सत्यं तदेव कथयति अग्रे मूले पश्यन्तु। असि अके अने च रञ्जेर्नलोपः वाच्यः। एवं खलु। अस्परतः भवति, अक्परतः भवति, अथवा अकपरतः भवति, अथवा अनपरतः भवति, अतः रञ्जधातोः नकारलोपः वक्तव्यः। अतः रञ्जधातोः शुनि सति अकादेशे सति नलोपः एतेन वार्तिकेन भवति रज अक रजक इति रूपं सिद्धं भवति। तदेव व्याख्याता कथयन्नस्ति। रजक इति रञ्जेः शिल्पिनि शुनि अकादेशे नलोपः इति। ततः रजकीति षित्वात् ङीप् रजकी इत्यपि खलु साध्यते। अत्रापि तदेव षिद्गौरादिभ्यश्च इत्यनेन ङीप् इति न क्षन्तव्यः, ङीष् इति। तत्र लेखनदोषः अस्ति पुस्तके। ङीष् भवति, अतः रजकी इति रूपं पक्षे सिद्धं भवति। अग्रे कथयति भाष्यमते तु। ततः पूर्वं व्याख्याता किं कथयति पश्यामः। नृतिखनिरञ्जिभ्य एव इति परिगणनात् मेयतन्तुसन्ताने इत्यस्मात् कृतात्वात् स्याद्वदः इति णप्रत्यये आतो युकि वाय इति सिद्ध्यति। अग्रे कथयति
भाष्यमते तु नृतिखनिभ्यामेवेति मूले उक्तं खलु। भाष्यमते तु नृतिखनिभ्याम् एव शृण् एवं खलु। व्याख्याता कथयति इदञ्च दंशसंज्ञसंज्ञांश्यपि इति सूत्रे भाष्ये स्पष्टम्। अग्रे आम्, परन्तु मूले किं कथयति ग्रन्थकारः, रञ्जेस्तु कुन् शिल्पिसंज्ञयोः इति कुन् नाम उणादिप्रत्ययः भवति रञ्जधातोः तु। अतः कुनः अकादेशः भवति, टाप् भवति, निमित्ताभावे अत्र ङीष् न भवति, टापि सति ततः एतदस्ति खलु प्रत्ययस्थात् कात् पूर्वस्य आदिदाप्यसुपः इत्यनेन इत्वे कृते रजिका इति रूपं सिद्धं भवति। पुंयोगे तु ङीष् भवत्येव, अतः रजकी इति सिद्ध्यति इति भावः। सम्यक्। अधुना व्याख्याता किं कथयति, ननु भाष्यमते कुनि रजकीति कथमित्यताः, पुंयोगे तु रजकीति इति अत्र केचन विशेषाः उक्ताः। समीचीनम्। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमं सूत्रं भवति गस्थकम् इति। तत्र गः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति गा इति आकारान्तस्य शब्दस्य। यथा विश्वपा विश्वपः तद्वत् गा गः। थकन् इति प्रथमान्तं विधीयमानं भवति। शिल्पिनी शुन् इत्यस्मात् शिल्पिनी इत्यनुवर्तते, धातोः प्रत्ययः परश्च इति च लभ्यते। व्याख्याता कथयति गः थकन् इति छेदः। अग्रे कथयति गै धातोः कृतात्वस्य ग इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तमिदं भवति। तदाह गायतेरिति। तत्र मूले सूत्रार्थः उच्यते गायतेः थकन् स्यात्। गै शब्दार्थकः एव खलु धातुः। थकन् इति प्रत्ययः भवति। शिल्पिनि कर्तरि नाम शिल्पिनि कर्तरि गम्यमाने इति भावः। अतः तत्र गाथकः इति रूपं साध्यते। गा थक विभक्तिकार्ये कृते सति गाथकः इति सिद्ध्यति। गै थक इति वस्तुतः आदौ, ततः आदेश उपदेशे इत्यनेन आत्वमत्र अवश्यं कर्तव्यं। गाथकः इति रूपं साधनीयम्। समीचीनं। गाथकः गाथकौ गाथकाः इत्यादयः प्रयोगाः अत्र भवन्ति इति एतावानेव विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति ण्युट्च इति। सूत्रे ण्युट् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। तत्र गस्थकन् इत्यतः गः इत्यनुवर्तते, शिल्पिनी शुन् इत्यतः शिल्पिनी इत्यनुवर्तते, धातोः प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। तत्र व्याख्याता कथयति चकारः उक्तसमुच्चये उक्तस्य समुच्चयार्थः। उक्तः कः, गः गै इति धातुः उक्तः। अतः सूत्रार्थः भवति गायतेर्ण्युट् थकञ्च शिल्पिनि कर्तरि। उक्तः थकन् वर्तते, नाम सोऽपि भवति इति भावः। व्याख्यातुः मते गायतेर्ण्युट् थकञ्च शिल्पिनि कर्तरि भवतः इति, अथवा स्याताम्। गायन इति कथयति आत्वे युक् ण्युटः
यु इत्येतस्य अनादेशः भवति निमित्ते च सति आतो युक्तन् कृतोः इत्यनेन युगागमः भवति गाय अक गाय अन गायन इति सिद्ध्यति। ततः व्याख्याता कथयति आदेशः इति आत्वस्य अनैमित्तिकत्वेन वृद्ध्यपेक्षया अन्तरङ्गत्वात्। यद्यपि गस्थकण्युट् च इत्येकमेव अन्तरङ्गता किं न पूर्वपङ्क्तिः पुनः पठामः। आदेशः इति आत्वस्य अनैमित्तिकत्वेन वृद्ध्यपेक्षया अन्तरङ्गत्वात् नाम युगे भवति इति भावः। गतपङ्क्त्या सम्बन्धः वर्तते नाम युगागमः एव भवति इति भावः। एवं खलु। अग्रे कथयति यद्यपि गस्थकन्युट् च इत्येकमेव सूत्रम् उचितं तथापि ण्युट् एव उत्तरसूत्रे अनुवृत्त्यर्थः योगविभागः। ण्युटः एव उत्तरसूत्रे अनुवृत्त्यर्थः अत्र योगविभागः कृतः वर्तते। नाम अग्रे यत् सूत्रम् अस्माभिः पठनीयं वर्तते तत्र सूत्रे ण्युटः एव अनुवर्तनं भवतु, थकनः न भवतु इत्येतदर्थम् इदं पृथक् सूत्रं कृतं वर्तते इति भावः। एवं खलु। अतः अयमत्र भवति विशेषः। सूत्र पृथक्तया सूत्ररचने अयं विशेषः भवति इति भावः। अस्तु, इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तदिदं भवति व्याख्याता इङ्गितं करोति हश्च। मूले पश्यामश्चेत् हश्च व्रीहिकालयोः इत्यस्ति। सूत्रे हः इति पञ्चम्यन्तं प्रथमं पदं भवति। हा इति एतस्य शब्दस्य पञ्चमीविभक्तेः एकवचनान्तं। च इति अव्ययपदं भवति। व्रीहिकालयोः इति सप्तम्यन्तं सप्तमीविभक्तेः द्विवचनान्तं भवति। व्रीहिश्च कालश्च व्रीहिकालौ इति प्रकृते इतरेतरयोगद्वन्द्वः अवगन्तव्यः। ण्युट् च इत्यतः ण्युट् इत्यनुवर्तते धातोः प्रत्ययः परश्च एते च अधिकाराः लभ्यन्ते। तत्र व्याख्याता कथयति ओहाक् त्यागे इत्यस्मात् ओहाङ्गतौ इत्यस्य च हः इति पञ्चम्यन्तं। त्यागार्थकोऽपि अत्र स्वीकर्तुं शक्यः धातुः ओहाक् इति, गत्यर्थकः अपि ओहाङ् इति स्वीकर्तुं शक्यः। तदा हाको हाङ्श्चेति मूले पश्यन्तु। हाको हाङ्श्च ण्युट् स्यात् व्रीहौ काले च कर्तरि। कर्ता यदि व्रीहिः अथवा कालः भवति तदा हाको हाङ्श्चेति। अस्तु, तत्र उदाह्रियते किं जहाति उदकमिति हायनो व्रीहिः। एवं खलु। उदकस्य त्यागम्, उदकं नाम जलं, जलस्य त्यागं करोति इति एतादृशः अयं हायनः व्रीहिः भवति। एवं खलु। तत्र हा इति धातोः तत्र ण्युट् प्रत्ययः तस्य यु इति अवशिष्यते, तस्य अनादेशः आतो युक्चुन् कृतोः इत्यनेन युगागमः हायन इति शब्दः सिद्धः भवति। इति व्रीह्यर्थे इदं। कालार्थे तु जहाति भावान् हायनो वर्षन् इति। भावान् अर्थात् पदार्थान् यः जहाति त्यजति तत् वर्षम् इत्युच्यते।
हश्च व्रीहिकालयोः इत्यनेन सिद्धिः समाना अस्ति। परन्तु एवं कर्तृर्थे विधीयते अयं ण्युट् यदि तत्रापि व्रीह्यर्थः कालार्थः एव कर्तुः अपेक्षितः इति भावः। नाम व्रीहिः तत्र कर्ता अथवा कालः तत्र कर्ता भवतु इति भावः। एवं खलु। अग्रे कथयति जिहीते प्राप्नोति वा इति। एतद्धातुद्वयमपि ओहाक् ओहाङ् वा जुहोत्यादिगणस्थं भवति। जुहोत्यादिभ्यः श्लुः इति भवति, द्वित्वादिकं कृत्वा जहाति इति एकत्र भवति। ङित्वात् आत्मनेपदत्वमपि भवति, अतः तत्र जिहीते इति क्रियापदं भवति। तर्हि गत्यर्थकः अयं धातुः, अतः गतेः अर्थः प्राप्तिरपि भवति। नाम प्राप्तिः अपि काचित् गतिरेव भवति। अतः जिहीते प्राप्नोति वा इति अर्थः तत्र उक्तः वर्तते। जहाति भावान् इति हायनः वर्षम् इति तु त्यागार्थकः यदि स्वीक्रियते तदा, प्राप्त्यर्थकः गत्यर्थकः यदि स्वीक्रियते तदा जिहीते अथवा प्राप्नोति इति अर्थः भवति। नाम तत्र आगामि कालविशेषस्य पदार्थान् गृह्णाति, एवं खलु। यः सः हायनः नाम वर्षः, नाम संवत्सरभूतः, संवत्सरविशेषः इति भावः। वर्षम् इति वस्तुतः अर्थः इति अत्र कथनस्य अभिप्रायः भवति इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता तत्र इङ्गितं करोति पृसृल्वः इति कथयति। वयं सूत्रं पठामः। पृसृल्वः समभिहारेवुन् इत्यस्य सूत्रम्। सूत्रे पृसृल्वः इति पञ्चमी विभक्तेः वचनं भवति। नैव, प्रथमा विभक्तिरेव अस्ति पृसृल्वः इत्यत्र, पञ्चम्यर्थे प्रथमा अस्ति। अस्तु, समभिहारे इति सप्तम्यन्तं भवति, वुन् इति प्रथमान्तं भवति। पृश्च सृच लूश्च पृसृल्वः इति इतरेतरयोगद्वन्द्वः। पञ्चम्यर्थे प्रथमा, व्यत्ययेन तद्भवति, एवं खलु। धातोः प्रत्ययः परश्च एते अत्र लभ्यन्ते। तत्र एतः अयं विषयः तत्त्वबोधिन्यां लभ्यते। पश्यन्तु कथयन् अस्ति सः। किं तत्त्वबोधिन्यां पञ्चमी स्थाने व्यत्ययेन जस् व्यत्ययेन भवति, एषा प्रथमा। नाम प्रथमायामपि जस् प्रत्ययः व्यत्ययेन अत्र भवति। अस्तु, सूत्रार्थः द्रष्टव्यः मूले। व्याख्याता कथयति लक्ष्यते इति। मूले पश्यामः। समभिहारग्रहणेन साधुकारित्वं लक्ष्यते। तत्र समविहारपदस्य साधुकारित्वम् अथवा साधुकारिता इति अर्थः ज्ञातव्यः। क्रियायां कुशलता इति वा अर्थः। नाम तद् व्याख्याता कथयति एतच्च भाष्ये स्पष्टं। नाम भाष्ये अयं विषयः उच्यते। नाम साधुकारित्वं समभिहारशब्दद्वारा अवगन्तव्यमत्र। अग्रे कथयति पृसृ लु येषां समाहारद्वन्द्वात् पञ्चमी, एवं खलु। पृसृल्वः, परन्तु तत्त्वबोधिन्यां तु तथा नास्ति। समाहारद्वन्द्वश्चेत् तथापि पञ्चमी विभक्तेः एकवचनम् एवं भवेत् वा इति चिन्तनीयम्।
सुलू इति शब्दः यः पठितः अस्माभिः शब्दाधिकारे तद्वद् अत्र व्यवस्था भवति वा? यतः ऊकारान्तः अयं शब्दः भविष्यति खलु। अतः एव तत्र तत्त्वबोधिन्यामुक्तं पञ्चम्यर्थे जस् विहितः वर्तते व्यत्ययेन इति। एवं खलु। नाम तर्हि अर्थः कः? नाम समभिहारार्थे गम्यमाने, नाम साधुकारितार्थे गम्यमाने पृ सृ लु एभ्यः धातुभ्यः उन् इति प्रत्ययः भवति इति अर्थः अत्र अवगन्तव्यः। सम्यक्। उदाहरणं पृ इत्येतस्य प्रवकः, पृङ्गतौ इति धातुः अस्ति खलु। पुनः अनादेशः भवति, धातोः गुणः भवति, सार्वधातुकारधातुकयोः तस्य अवादेशः भवति। प्रव अक प्रवक विभक्तिकारे कृते सति प्रवकः। एवं खलु। सृगतौ इति धातोः उनि सति सरकः, सृ वु सृ अक गुणः रपरः सन् उर्णरपरः, सर अक सरक विभक्तिकारे कृते सरकः इति रूपं सिद्धं भवति। लवकः लूञ् छेदने इत्यस्मात् धातोः वु तस्य अकादेशः लु अक, ततः गुणः लो अक लव अक लवक विभक्तिकारे कृते लवकः इति रूपम् अत्र सिद्धं भवति। समीचीनम्। ततः अग्रे अधुना पश्यामः। अस्मिन् सूत्रे एतावानेव विशेषः। सूत्रं भवति अग्रे आशिषि च इति। आशिषि इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। प्रसुल्वः समविहारे उन्नित्यतः उन्नित्यन् वर्तते। धातोः प्रत्ययः परश्च। एते च अधिकाराः अत्र लभ्यन्ते। तत्र सूत्रार्थः उच्यते मूले। आशीर्विषयार्थवृत्तेः धातोः इति अध्याहृत्य स्थापनीयमत्र। नाम आशीर्विषयार्थवृत्तेः धातोः, नाम यः धातुः आशीर्विषयार्थवृत्तिः भवति, नाम आशीर्वादार्थे वर्तनं वृत्तिः यस्य धातोः भवति, तस्मात् वुन् प्रत्ययः भवति कर्त्रर्थे इति तत्र उच्यते। अतः तत्र उदाह्रियते। जीवतात् जीवकः व्याख्यातः जीवकी आशास्यमानजीवनक्रियाश्रयः इत्यर्थः। जीवप्राणधातोः इति धातोः उन् प्रत्ययः प्रकृते भवति। जीव अकजीवक प्रत्ययः सस्य ऋत्विसर्गे सति जीवकः इति रूपं सिद्धं भवति। नाम भवान् जीवितः भवतु, भवतः जीवनं भवतु इति आशीर्वादविषयः अत्र वर्तते। सम्यक्। ततः नन्दतात् नन्दकः गतोदाहरणे जीवतात् इति कीदृशः प्रयोगः इति चेत् सः प्रयोगः तत्र आशिषि लोटः प्रयोगः वर्तते। तुह्योस्तादङ्गाशिष्यन्यतरस्याम् इति अस्माभिः पठितमस्ति। नन्दतात् तर्हि
अत्र नद धातोः खलु टुनदि समृद्धौ इति धातुः भवति खलु, तस्मात् अत्र वुन् प्रत्ययः भवति। वुनि च सति अत्र अयं प्रयोगः सिद्धः भवति। नन्दकः। अग्रे गच्छति आशीः प्रयोक्तुर्धर्मः खलु। व्याख्याता कथयति एवं नन्दकः आशीरिति आशासनम् अयम् इत्थं भूयात् इति प्रार्थनं शब्दप्रयोक्तृकर्तृकमिति यावत्। ततः आशासितुः पित्रादेः इयं युक्तिः, सः एवं प्रयोगं करोति, तदेव मूले उक्तं खलु। आशासितुः पित्रादेः इयं युक्तिः जीवकः अथवा नन्दकः पठकः एवं खलु, लेखकः इति कथयति। इत्थं नन्दकशब्दप्रयोगः इति मूले उक्तं खलु। नैव, मूले तु नन्दकः इति पूर्वमेव खलु साधितं। नाम एवमेव नन्दकशब्दस्यापि प्रयोगः कर्तव्यः इति भावः। औचित्यादिति भावः, नाम औचित्यं, नाम आशीर्वादार्थपरकम् औचित्यं वीक्ष्य प्रकरणादिना तत्र अयं प्रयोगः युक्तः भवति, युज्यते, तत्र प्रयोक्तव्यः इति भावः खलु। अग्रे गते इति तृतीयाध्यायस्य प्रथमः पादः। आशिषि च इति अन्तिमं तत्र सूत्रं भवति। तृतीयाध्यायस्य प्रथमः च पादः अत्र सम्पन्नः भवति। इदानीं वयं तृतीयाध्यायस्य द्वितीयपादे प्रवेशं करिष्यामः। तत्र कथयति व्याख्याता अथ तृतीयाध्यायस्य द्वितीयः पादः। तृतीयस्य अध्यायस्य द्वितीयः पादः अधुना आरभ्यते इति। कर्मण्यण् इत्यस्ति। श्रुतपूर्वं सूत्रं पठ्यमानं तु अत्र वर्तते। उपपदमतिङ् इति सूत्रपठनवेलायां कुम्भकार इति प्रयोगसाधनवेलायाम् एतद्विषये तत्र अस्माभिः श्रुतं। तत्र कर्मणि इति सप्तमी विभक्तेः एकवचनम्, अण इति तु प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। धातोः प्रत्ययः परश्च, एते अधिकाराः अत्र लभ्यन्ते। तत्र व्याख्याता कथयति कर्मण्युपपदे इति। मूले सूत्रार्थः दृश्यते खलु। कर्मण्युपपदे धातोः अणस्य अण्प्रत्ययः स्यात्। कथमयमर्थः आयातः इति चेत् तत्रोपपदं सप्तमीस्थम् इत्यत्र तत्र इत्यनेन इदं लभ्यते इति तत्रैव उक्तं। नाम तत्रोपपदं सप्तमीस्थमिति सूत्रव्याख्यानवेलायां तत्र इत्यनेन इदं लभ्यते। नाम तत्र धातोः अधिकारे सप्तमीस्थं यद् भवति तद् उपपदम् इति भवति इति अस्माभिः अनुपदमेव पूर्वं व्याख्यातम् इति भावः। प्रत्ययस्तु कर्तर्येव, नाम अयं यः प्रत्ययः विधीयते उपपदे सति सः तु कर्तर्येव, नाम तद्वत् प्रकृते यः अण विधीयमानः अस्ति सः अण अपि कर्तृर्थे एव विधीयते इति भावः। अग्रे कथ्यते उपपदसमासः उपपदमतिङ् इत्यनेन इति भावः इति। समासविधायकम् इदं च सूत्रम् अस्माभिः पूर्वं सुष्ठुतया पठितमेव अस्ति। सम्यक् इति अद्यतनपाठे एतावानेव विशेषः भवतु। अस्य उदाहरणचर्चा अस्माभिः अग्रिमे पाठे करिष्यते। अन्ये च विषयाः अत्रत्याः अग्रिमे पाठे पठिष्यन्ते। अद्यतनपाठः अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते पूर्वकृदन्तप्रकरणस्यास्य अयं पञ्चमः पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।